भावपदव्यपितरस्पदास्थिता या यज्ञशालासु न धूमवर्त्मभिः तदन्न तृप्तैरसुभृद्विरीडिता अव्यक्तलिङ्गावधूतसेविताः नैतेन देहेन हरे कृतागसो देहोद्भवेनानमलं कुजन्मना व्रीडा ममाभूत् कुजनः प्रसङ्गतः तज्जन्मधिज्ञो महताम् अवध्यकृत् गोत्रं त्वदीयं भगवान् ऋषध्वजो दाक्षायणीत्याह यदा सुदुर्मणाः यतेतनर्मस्मितमाशु दद्यहम् युत्रक्ष्ये तत्कुणपं त्वदङ्गजम् मैत्रेय उवाच इत्यध्वरे दक्षमनूज्य शत्रुघ्न शितामुदीचीं निशसा न शान्तवाक् दृष्ट्वा जलं पीतदुकूलसंवृता लीलदृग्योगपथं समाविशत् कृत्वा समानामनिलौजितासना सोदानमुत्थाप्य च नाभिचक्रतः शनैर्हृदि स्थाप्य धियोरति स्थितम्
कण्ठाद्भ्रुवोर्मध्यमनिन्दितानयत् एवं स्वदेहं महता महीयसा समारोपितमङ्कमादरात् विहासति दक्षरुषा मनस्विनी दधार गोत्रेषु अनिलाग्निधारणा ततस्वभर्तुश्चरणाम्बुजासवम् जगद्गुरो चिन्तयति न च परम् ददर्श देहो हतकल्मषा सति सद्यः प्रज्ज्वाल समाधिजग्निना तत्पश्यतां के भुविचाद्भुतं महत् आहा इति वादः सुमहान जायत अन्तःप्रिया दैवतमस्य देवी यः वसुकेन सती प्रकोपिता अहो अनाट्यं महदस्य पश्यत प्रजापतेर्यस्य चराचरं प्रजाः यः वसून्यद्धिमतात्मजा सती मनस्विनी मानमभीक्ष्णमर्हति सोऽयं दुर्वर्षहृदयो ब्रह्मधुक्ष लोकेऽपकीर्तिं महतीमवाप्स्यति यदङ्गज
यजां स्वां पुरुषद्विदुध्यताम् न प्रत्यषेदन्तये पराधतः वदत्येवं जने सत्या दृष्ट्वा सत्यागमद्भुतम् दक्षं तत्पार्षदा हन्तुम् उदतिष्ठन्नुदायुधाः तेषाम् आपततां वेगम् निशाम्य भगवान् भृगुः यज्ञेन यजुषाम् दक्षिणाग्नौ जुहावः वर्युणाहूयमाने देवा उत्पेतु रोजसा त्रिभवो नाम तपसा सोमं प्राप्ता सहस्रशः तैरलादायुधैः सर्वे रमथा सह गुह्यकाः हन्यमाना दिशो वेजुः उषद्भिर्ब्रह्म तेजसा